दशकम् 20 नारायणाखिलगुरु बहवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः। प्रियव्रतस्य प्रियपुत्रबोधात् आग्नेध्रराजा दुदितो हिनाभिः त्वां दृष्टवानिष्टधमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवान् स्थिरो दधाभर्हि विश्वमूर्ते नाभे प्रियायामतमेरुदेव्यां त्वमंशतो भूर्वृषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गदकिलानन्दपदं पदं ते इन्द्रस्वदुष्कर्षकृतादमर्षात् बवर्षनास्मिन्न जना बवर्षे यथा तथा त्वं निजयोगशक्त्या स्ववर्षमेन व्यददासुवर्षं जितेन्द्रदत्तां कमनीं जयन्तीं तोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजां येषां क्षितीशो भरदोग्रजन्मा न वा भवन्योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्या वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अथा जटोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीनात्मरसाभिलीनः शयव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरुवातन्यात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।